तत् एकम् अङ्गीक्रियते वा? नीलत्वम् इति उच्यते चेत् एकमिति अङ्गीकुर्मः। अवश्यं, यतोहि यद् व्यावर्त्यं तद् विशेष्यं। तर्हि नीलत्वम् एव अङ्गीकर्तव्यं, नीलः इति नाङ्गीकर्तव्यं। नीलः चेत् नीलत्व विशिष्टः पदार्थः अङ्गीकर्तव्यः। नीलत्वं चेत् एकं न वा? तर्हि घटः नीलः अथवा नीलः घटः इति प्रयोगेन एकमेव नीलत्वं कस्मात् व्यावर्त्यते? सत्यम्। इदानीम् अहं प्रश्नस्य अनुवादं करोमि, तेन मम उत्तरे सौकर्यं भवति। इदानीं महाराजेन उच्यते यत् मया तद् विपर्ययेण प्रतिपादितम् उभयथा। नीलो घटः इत्यत्र नीलः एकवारं विशेषणरूपेण एकवारं विशेष्यरूपेण उपस्थापितं। महाराजस्य प्रश्नः अस्ति यत् नीलः इति उच्यते, तत्र वस्तुतः नीलत्वम् एव गुणः भवति। तं गुणं कुतः व्यावर्तनीयं? यथा तस्य तत्र विशेष्यत्वम् आगच्छेत् इति इदानीं मया उच्यते। वस्तुतः मया तत्रैव प्रतिपादितम्। इदानीं पश्यतु, नीलत्वं यदि एकत्वेन भासते, निरुपाधिकत्वेन भासते, तर्हि न स्वीकुर्मः। तत्र व्यावर्तक नाम किञ्चिदपि व्यावर्तकम् अनपेक्षितमस्ति। परन्तु यदि तत्र नीलत्वं सोपाधिकत्वेन अङ्गीक्रियते, मया यथा उपपादितं प्रसङ्गः एवम् आसीत्, नीलः घटः, नीलः पटः, नीलः मठः, नीलः आकाशः इति तत्र किम् आगच्छति? आकाशगतनीलत्वं, घटगतनीलत्वं, तद्गतनीलत्वम् एवं। तत्र नीलत्वं निरुपाधिकत्वेन न अवतिष्ठते, सोपाधिकत्वेन अवतिष्ठते। अतः यदा घटपदम् उच्चार्यते तत्र तत्र इतरगतनीलत्वं यद्यद् भवति तद् व्यावृत्तं भवति। इदानीम् अपरम् उदाहरणम् अनेन बुध्यते, यतः यत्र लौकिकपरीक्षकाणां बुद्धिसाम्यं सदृष्टान्तः। इदानीं घटाकाशः मठाकाशात् भिन्नः न वा इति प्रश्नः। अरे आकाशः, तत्र कुतः भेदः अङ्गीकर्तव्यः इति? आकाशः एकः एव भवति। तत्र अहं कथयामि, न, घटाकाश इति घटाकाशः भिन्नः, मठाकाश इति मठाकाशः भिन्नः। यदा घटाकाश इति उच्यते घटं विशेषणं भवति, यत् मठाकाश उच्यते मठं विशेषणं भवति। कुतः? इतरेभ्यः आकाशेभ्यः व्यावर्त्यते। अतः सोपाधिकदृष्ट्या एव अत्र विशेषणभावः प्रस्तुतः, न निरुपाधिकदृष्ट्या। निरुपाधिकदृष्ट्या तत्र न विशेषणविशेष्यभावम् अङ्गीकुर्मः। धन्यवादाः। स्वामिनः जपसिद्धानंद महाराजान् सम्प्रार्थयिते उपनिषत्सु ओंकारोपासनम् इति विषयं प्रस्तुवन्तु। ओम नमो भगवते रामकृष्णाय। आप्रातः वयं शृणुमः वेदान्तविषयिणी चर्चा सम्यक्तया प्रचलति। मञ्चे उपस्थितान् स्वामिनः प्रणम्य अन्येभ्यः विद्वद्भ्यः महोदयाय च यथायथं नमस्कारादिकं विनिवेदयामि। अत्र पुरतः स्थिताः मान्याः अध्यापकाः, मान्याः विद्वांसः, अन्ये अध्यापकाः अध्यापिकाः, प्रियाः छात्राः छात्राः च। विषयः अस्ति वेदान्तेषु ओंकारोपासनम् इति। शब्दद्वयम् अत्र। वेदान्तेषु इति वेदान्तो नाम कः सर्वैः ज्ञातपूर्वः। अन्तशब्दस्य त्रिधा अर्थः शक्यते। अन्त्यम् इति, मध्यम् इति, सारभागः इति। वेदस्य अन्त्ये आम्नायते उपनिषदिति अन्त्यार्थोऽपि संगच्छते। वेदस्य सारभागः उपनिषदिति सोऽपि अर्थः संगच्छते। एतादृशेषु वेदान्तेषु ओंकारोपासनं कथं प्रस्तुतम् इति विषयः। ओंकारोपासनम्, ओंकारः तस्य उपासनं, तद्विषयकम् उपासनम्। आदौ ओंकारो नाम कः?
ओंकारः प्रणवः इति उच्यते, तेन अर्थबोधः न भवति, इतोपि कठिनं भवति। तर्हि ओम् इति कः? आदौ शब्दशास्त्रदृष्ट्या ओंकारस्य अर्थं जानीमः। अवरक्षणगतिकान्तिप्रीतितृप्ति इति प्रायेण 20 अर्थाः प्रोक्ताः अवधातोः पाणिनीयधातुपाठे। अतः कोशेषु लिख्यते अवरक्षणादौ इति। तस्मात् धातोः औणादिकः मन् प्रत्ययः क्रियते, कर्तृर्थे क्रियते, अवति इति ओम् इति सिद्ध्यति। अवतेश् टिलोपश्च इति औणादिकं सूत्रं, तेन टिलोपः अपि विधीयते, प्रत्ययस्य न तु प्रकृतेः। भवतु स शाब्दिकविचारः। अवति इति ओम्, रक्षति इति ओम् इति आगतम्। अस्य उपासनम् उक्तम् उपनिषत्सु, ब्रह्मसूत्रे अपि प्रतीकविषयः आगच्छति। ब्रह्मसूत्रे तत्र तद् व्याख्यातमस्ति भाष्यकारेण, गीतायामपि अस्ति। किमर्थम् ओंकारस्य उपासनम् उच्यते, अथवा अस्माभिः तत्र किमर्थं रतिः स्यात्, रुचिः स्यात् इत्युक्ते, अधुनातनाः वयं तु सर्वं संक्षेपेण इच्छामः। अर्धघण्टात्मकं भाषणं यदि 20 निमेषेभ्यः अन्तरे एव समाप्यते, आनन्दः उपजायते। एवमेव उपासनमपि यदि लघु स्यात् तद्वरम्। लघुनोपायेन शब्दज्ञानार्थं व्याकरणमिति महाभाष्यकाराणां वचः। तथैव ऋषयः अपि एतत् ज्ञातवन्तः। जनाः अस्मदीयाः लघुमुपायं वाञ्छन्ति। मननात्रायते इति मन्त्रः, किन्तु मन्त्रः दीर्घः भवति चेत् कः वा तत् जपेत्। गायत्री मन्त्रे 24 अक्षराणि इति कृत्वा न कोऽपि करोति एव जपम्। अतः ऋषयः ओंकारं बोधितवन्तः। केवलम् ओम् इति उच्यताम्, तेनैव अलम्। तच्च उपासनं कथं करणीयम् इत्यपि उपनिषत्सु एव विवृतं विद्यते। अत्र भगवतां श्रीरामकृष्णपरमहंसचरणानां वचनमेकम् आदौ उदाहृत्य अनन्तरम् उपनिषत्सु प्रविशामि। श्रीरामनामस्य श्रीकृष्णनामस्य वा उच्चारणमात्रेण यस्य चक्षुषोः आनन्दाश्रुः निस्सरेत्, तस्य पुनः सन्ध्यादि आचरणानाम् आवश्यकता का? सन्ध्यादि उपासनानि गायत्री मंत्रे विलयं गच्छन्ति, गायत्री मंत्रश्च ओंकारे लयं गच्छति इति परमहंसचरणानां वचः। अतः सर्वसाररूपेण ओंकारः प्रस्तूयते। अयम् ओंकारः एव प्रणवः प्रतीकः इत्यपि उक्तः। तस्य वाचकः प्रणवः इति योगसूत्रे तद् उक्तमस्ति। योगशास्त्रं तत् वेदान्ते नास्ति वा इत्युक्ते तत्रापि अस्ति। परमात्म प्रतीकं हि तत् इति शङ्करभगवत्पादानां वचः छान्दोग्योपनिषद्भाष्ये। शाब्दिकविवरः प्रोक्तः। उपनिषत्सु एव ओंकारस्य स्वरूपं किम्, शाब्दिकं स्वरूपं किम् इत्यपि उक्तं। तत्र धातुप्रत्यय प्रकृतिप्रत्यय विभागेन न उच्यते। अथर्ववेदीया नारायणोपनिषत् काचित् विद्यते। अथ पुरुषो ह वै नारायणो कामयत प्रजासृजेयेति इति आरभ्यते। तत्र एकं वाक्यम् एवमस्ति, अकार उकार मकार इति तान् एकधा समभरत् तदेतद् ओम् इति उक्तम्। अत्र अस्माकं प्रमाणं विद्यते ओंकारस्य अ उ म मकारः एतेषां समाहाररूपः ओंकारः इत्यत्र इदमेकं प्रमाणम्। तान् एकधा समभरत् तदेतद् ओम् इति। अतः ओंकारोच्चारणे सति एतद् अक्षरत्रयमपि प्रोक्तं स्यात्। अनेन किम् आयातम्?
तत्र विवेकानंद स्वामी पादानाम् एकं वचनम् अवश्यं स्मर्तव्यम्। ओंकारे एव सर्वं वाङ्मयं निहितम् अस्ति इति स्वामी पादाः प्रोक्तवन्तः। कथं निहितं? वस्तुतः अनेके सूक्ष्म विषयाः ऋषीणां योगदृष्ट्या ज्ञाताः बोधिताश्च। वयं कथं जानीमः? वयमपि चेष्टितुं शक्नुमः। कथं? स्वामीपादाः वदन्ति ओंकार घटक अक्षराणि यानि त्रीणि सन्ति। अकारः इति सर्वेपि छात्राः अवगच्छन्ति, अतः इमं विषयं प्रस्तौमि। अकारस्य उच्चारणस्थानं किम्? कण्ठः। उकारस्य उच्चारणस्थानं किम्? मकारस्य ओष्ठौ इति कृत्वा कण्ठादारभ्य ओष्ठपर्यन्तम् एव सर्वाणि अपि वर्णोत्पत्तिस्थानानि व्यवस्थापितानि। अतः एतद् मध्यपतितानि सर्वाण्यपि अक्षराणि ओंकारे अन्तः पान्ति इति नैतदयुक्तम् इति स्वामिनां विवेकानंद स्वामी चरणानां वचः इदं। सत्यमेव प्रोक्तं तैः। तत्रापि अपवादभूतेन सन्ति केचन उरस्थानीयानि अपि अक्षराणि सन्ति, तत्र समाधानं भिन्नं विद्यते। हकारं पञ्चमैर्युक्तम् इति शिक्षायां, पाणिनीयशिक्षायां तद्भिन्नं। प्राधान्येन खलु व्यपदेशः एवमुच्यते। अतः सर्वं वाङ्मयम् ओंकारे एव निहितमस्ति। यः यम् एव वर्णम् उच्चरेत् तद् ओंकारस्य अन्तः भवति इति कृत्वा ओंकारोपासनद्वारा एव सर्वेषां मन्त्राणां जपं कृतं स्यात्, जपः कृतः स्यात्। एतदेकं समाधानम्। अन्यदेकं वक्तव्यं। वयं सर्वे अधुना किं वाञ्छामः? गिफ्ट दीयते चेत् पूर्वं चॉकलेट, बालानां वस्त्रम् अथवा तेषां क्रीडनकं किमपि दीयते स्म। अधुना तत्सर्वं कः वाञ्छति? अधुना युष्माभिः दीयते चेत् मोबाइल देयम् अथवा पेनड्रैव देयम्, एवं किमपि देयं भवति। ऋषयः एतत् पूर्वमेव सम्पादितवन्तः। दीर्घम् एकं सूक्तम्, अग्निसूक्तम्, अग्निमीळे इति आरभते चेत् सः निद्रां गच्छति, नैतद्युज्यते। अतः यथा अधुनाकालीनाः वाञ्छन्ति पूर्णम् एकं सी लैंग्वेज इति कंप्यूटर द्वारा शिक्षितुं बहु दीर्घं भवति, मास्तु अन्यत् किमपि वदन्तु लघुना उपायेन, मास्टर पासवर्ड, एडमिनिस्ट्रेटर पासवर्ड इत्यादि किमपि वदन्तु, तादृशं भवति एतत् ओंकारः। ओंकारे उच्चरिते सति सर्वेपि मन्त्राः उक्ताः भवन्ति। एतद्विषये कानिचन उपनिषद्वचनानि पश्यामः। ओम इति ब्रह्मा ओमिति इदगं सर्वम् इति तैत्तिरीयोपनिषदि। तत्र किं प्रोच्यते? ओम इति ब्रह्मा। ओम तु शब्दः। अधुना यः अस्माभिः अवलोकितः शब्दः कथं ब्रह्म भवति इत्युक्ते तत्र अभिधान अभिधेययोः अभेदः उच्यते। छान्दोग्यभाष्ये, माण्डूक्यभाष्ये प्रथममन्त्रस्य भाष्ये एव आचार्य भगवत्पादाः तयोः ऐक्यं प्रतिपादितवन्तः। तत् अनन्तरम् अवलोक्यताम्। ओम इत्येतदक्षरमिदं सर्वं तस्योपव्याख्यानं भूतं भवत् भविष्यदिति सर्वमोंकार एव यच्च अन्यत् त्रिकालातीतं तदप्योंकार एव इति माण्डूक्योपनिषदः प्रथममन्त्रः। तत्र तस्य ओम इत्येतदक्षरमिदं तस्य उपव्याख्यानम् इति उक्तं। तस्य नाम कस्य? परापरब्रह्मरूपस्य अक्षरस्य इति भाष्यम्। परापरब्रह्म इति कुत उच्यते? परं ब्रह्म चेदुच्यते तस्य ज्ञानमेव न घटते अस्माकम् अधुना दशायां। यदा योगिचक्षुः उन्मील्यते तदा प्रायेण तस्य बोधः ग्रहणं वा स्यात्। परब्रह्मणः ग्रहणं न भवति, तथापि तत्स्फुरणं वा स्यात्, किन्तु तत्तु परम्। अधुना किं स्यात्? अपरब्रह्मणः वा ज्ञानं शक्यते। तस्य अपि उपव्याख्यानम् इति भाष्यकारस्य अभिप्रायः। उपव्याख्यानं नाम किम्?
ब्रह्म प्रतिपत्युपायत्वात् ब्रह्म समीपतया विस्पष्टं प्रकथनम् उपव्याख्यानं प्रस्तुतं वेदितव्यम् एतत् प्रस्तुतं वेदितव्यम् इति मन्त्रस्य अर्थः इति भाष्यकारः। ततः सर्वस्य वेदस्य अपि सारः उपनिषत् इत्यपि प्रतिपादनीयम्। अतएव शान्तिमन्त्रम् इति यद् अस्माभिः यः मन्त्रः पठ्यते यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव इति अस्ति। यश्छन्दसां नाम वेदानां ऋषभः ऋषभः गौः गौः न अत्र ऋषभशब्दः श्रेष्ठवाची वैदिकप्रयोगः अयं। केवल ऋषभशब्दस्य श्रेष्ठवाचित्वं नास्ति। यथा कोशकारः अमरकोशकारः वदति समासान्ते एव तस्य श्रेष्ठवाचित्वम् इति। अत्र तु समासो नास्ति, वैदिकप्रयोगः अयं। यश्छन्दसां ऋषभः श्रेष्ठः, छन्दः वेदः, तेषां श्रेष्ठः कः? ओङ्कारः। सर्ववेद प्राधान्येन तस्य उक्तिः। अनन्तरम् उच्यते कठोपनिषदि सर्वे वेदा यत् पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओम इत्येतत्। सर्वे वेदा यत् पदमामनन्ति बोधयन्ति प्रतिपादयन्ति तपांसि सर्वाणि च यद्वदन्ति फलत्वेन यदिच्छन्तो ब्रह्मचर्यं चरन्ति अत्यन्तं कठिनं तपः इति खलु उच्यते ब्रह्मचर्यं। तत् किमर्थं चरन्ति यतयः इत्युक्ते एतत् प्राप्त्यर्थं। तत्ते पदं तादृशं यत् पदम् एतत् सर्वं वदति किं तद् ओम इत्येतत् इति उपनिषद् ऋषिः। तत्र एकं सुन्दरम् उदाहरणं प्रदर्श्यते। सर्वोऽपि वेदः ओंकारे निहितः इति उच्यते। सुखमयम् अस्ति एतद् वचनं, यतः सर्वस्य वेदस्य पाठः तु न क्रियते, तावान् क्लेशः न अस्माभिः सह्यते। तर्हि ओंकारपाठेन सर्वोऽपि वेदपाठः सिद्धः इत्युक्ते सुखं तु भवति, किन्तु मनः एव न अङ्गीकरोति न भोः, कथं स्यात् एतत्? पण्डिताः आप्रातः उपविश्य आचारसम्पन्नाः वेदं पठन्ति, वयम् अत्र उपविश्य 5 निमेषं यावत् ओम् इति वदामः चेत् तत् समावयं किं भवेम इति अस्माकमेव मनः सन्दिहानं तिष्ठति। तत्र एवं समाधानं भवेत्, केवल ओंकारपाठेन न भवेत्। तर्हि किं स्यात्? अश्वत्थवृक्षस्य एकं पर्णं स्वीकुरुत, जले 10 दिनानि यावत् प्रक्षिप्य स्थापयत। अश्वत्थवृक्षस्य पर्णमेकं जले 10 दिनानि यावत् स्थापयत। तत्र हरिद्वर्णभागः सर्वोऽपि विलीयते, केवलं शङ्कवः एव अवशिष्यन्ते पर्णस्य। तत् ज्ञायते खलु? पर्णस्य केवलं शङ्कवः, तत्र मध्ये छिद्राणि दृश्यन्ते। एतद् उदाहरणं दर्शयति उपनिषत्। अग्राह्यं तत्त्वं न वक्ति। उपनिषत् रसहीना इति न वक्तव्यं। तत्र रसः अस्ति, ग्रहणे सामर्थ्यम् अस्माकं नास्ति इति वक्तुं शक्यते। तत्र अस्ति, तत्र उच्यते किमिति उच्यते? तद्यथा शङ्कुना सर्वाणि पर्णानि सन्तृण्णानि एवं ओंकारेण सर्वा वाक् सन्तृण्णा एवं ओंकार एवेदगं सर्वम् ओंकार एवेदगं सर्वम् इति छान्दोग्योपनिषदि उक्तम्। शङ्कुना सर्वाणि पर्णानि सन्तृण्णानि अभिव्याप्तानि यथा तथा एकेन ओंकार रूपेण शङ्कुना सर्वा वाक् सन्तृण्णा अभिव्याप्ता इति साधु युक्तिसम्पन्नं वचः इदम्। ततः समस्तस्य एतत् एकः विषयः अयं सर्ववेदसारः ओंकारः इति। ऋषयः इतोपि अग्रे गत्वा सर्वस्य सारः ओंकारः इति प्रोक्तवन्तः। सर्वस्य सारः जगति ये पदार्थाः सन्ति अथवा जगत् बहिः अपि अन्ये लोकाः ये सन्ति सर्वस्यापि सारः ओंकारः इति उच्यते। एतत् कथं स्यात्? तत्र एवमस्ति, किञ्चन आख्यानं विद्यते उपनिषदि। तत्र चितः कश्चन भागः केवलम् अत्र पठ्यते।
प्रजापतिः कः? ब्रह्मा। सः लोकान् अभ्यतपत्। सिसृक्षुः सः लोकान् मनसा एव प्रकल्पयति। आदौ यस्य ज्ञानमयं तपः इति खलु उच्यते, सः कीदृशं तपः करोति? सर्वेषां सारभूतः अंशः कः इति आदौ मनसि चिन्तयति। तस्य एव सः आदौ सृष्टिं करोति। ततः अन्ये सर्वे पदार्थाः निर्यान्ति इति धिया। प्रजापतिर्लोकान् अभ्यतपत् तेभ्यः, तन्नाम सर्वेभ्यः 14 लोकेभ्यः तप्तेभ्यः त्रयी विद्या सम्प्रास्रवत्। प्रजापतिः चिन्तयति, 14 लोकान् अपि चिन्तयति। न सृष्टाः चेत् कुतः 14 लोकाः इति एवं प्रश्नः न कार्यः। समाधानं वक्तुं शक्यते इति भिन्नं। यत्र यत्र आख्यानं भवति तत्र सारः केवलं ग्राह्यः। प्रजापतिर्लोकान् अभ्यतपत्, तत्र साररूपेण त्रयी विद्या सम्प्रास्रवत्। त्रयी नाम वेदाः। ताम् अभ्यतपत्, तन्नाम ततः अपि सारः कः इति सः चिन्तयति। तत्र किमायातम्? एतान्यक्षराणि सम्प्रास्रवन्त भूर्भुवस्वरिति। भूर्भुवस्वरिति किमेतत्? भूः, भुवः, स्वः, क्वचित् पाठभेदः सुवः इत्यपि। किम् एतत् इत्युक्ते व्याहृतयः। एतास्तिस्रो व्याहृतयः इति तैत्तिरीये। व्याहृतिः नाम कः? उच्चारणं। किम् उच्चारणम्? एतेषाम् उच्चारणेन किम् आयातं? लोकत्रयमपि सङ्गृहीतं भवति। कथं? वयं चेत् कस्यचन पुरुषस्य नाम आह्वयाम, झटिति पुरुषः उपस्थितः भवति। एवं खलु? हे माधव इति उक्ते सति कश्चन माधवनामा पुरुषः उपस्थितः भवति। तथा तन्नाम शब्दस्य शक्तिः इयं। किमिति? नाम्नि उच्चारिते तद्वाच्यः पदार्थः उपस्थितः भवति। यत्र उपस्थातुं न शक्यते तत्र बुद्धौ तु उपस्थितिः स्यादेव। एवं रूपेण अत्र त्रयीं सः साररूपेण प्राप्तवान्। ततः त्रयीं नाम वेदानपि सः अभ्यतपत्। ततः भूर्भुवस्वः इति व्याहृतित्रयं तेन सारत्वेन ज्ञातं। ततः एतेषां तान्यभ्यतपत्, तेभ्यः अभितप्तेभ्यः ओङ्कारः सम्प्रास्रवत् इति। एवं रूपेण सर्वेभ्यः लोकेभ्यः साररूपेण सः ओङ्कारं सङ्गृह्णीतवान्। एषा भूतानां, पुनः तत्रैव उच्यते उद्गीत उपासनम् इति। छान्दोग्ये एव ओङ्कारोपासनम् उच्यते। तत्र अयं विषयः। सर्वेषां भूतानां पृथिवी रसः, सारभूतभागः। पृथिव्या आपो रसः, अपाम् ओषधयः रसः, ओषधीनां पुरुषो रसः, पुरुषस्य वाग्रसः, वाचः हृद्रसः, ऋचः सामरसः, साम्नः उद्गीतो रसः। एवं बहुप्रकारेण उच्यते। तत् शनैः अनन्तरम् अध्येयम्। अधुना अन्यः विषयः अत्र वक्तव्यः। ओङ्कारः एवं प्राधान्यं किमर्थम् आवहति इत्युक्ते, तत्र केचन वदन्ति, एवं स्मृतिवाक्यमपि अस्ति, ओङ्कारश्चार्थशब्दौ च द्वावेतौ प्रसिद्धोऽयं ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मान् माङ्गलिका उभौ इति तदेकं वचः। ततोपि प्रमाणतया वयं गीताशास्त्रम् उदाहरामः। गीताशास्त्रे किं प्रोक्तमस्ति? ओम तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। अतः तस्मात् तस्मादोमित्युदाहृत्य यज्ञदान तपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम् इति उक्तम्। अतएव वयमपि प्रारम्भे ओङ्कारं पठामः। मन्त्र आदौ मङ्गलाचरणं क्रियते, मङ्गलाचरणस्य आदौ ओङ्कारः क्रियते। अतः शुद्धित्वमपि आगतं। तत्रैव गीताभाष्ये शङ्करभगवत्पादाः अत्यन्तं समर्थतया प्रतिपादितवन्तः। ओङ्कारे उच्चारिते सति
तत् ब्रह्मणः निर्देशः इति सत्यं, तेन च किमायातम् इत्युक्ते सर्वं शुद्धं भवति। तस्मात् ओमित्युदाहृत्य यज्ञदानतपक्रियाः आचर्यन्ते। अधुना केवलम् एकं श्लोकम् उदाहृत्य अहं समाप्तिं करिष्यामि। उपासना कथं कार्या इति। आदौ उपासना नाम का अथवा उपासनं नाम किम् उभयतापि साधु। शङ्करभगवत्पादानां वचः एव वदामि, यतः वेदान्ते खलु तुल्यप्रत्ययसन्ततिः असङ्कीर्णा च अतत्प्रत्ययैः इति लक्षणं प्रोक्तं। क्वचित् शास्त्रेषु तैलधारावत् चित्तस्य चित्तवृत्तिप्रवाहः इत्यपि व्याख्यातः अस्ति। अत्र स्वयम् आचार्य भगवत्पादा लिखन्ति, तैत्तिरीयोपनिषद् भाष्ये शिक्षावल्यामेव अस्ति। तुल्यप्रत्ययसन्ततिः असङ्कीर्णा च अतत्प्रत्ययैः। सन्ततिः इत्युक्ते प्रवाहः, प्रत्ययसन्ततिः ज्ञानप्रवाहः, तुल्यप्रत्ययसन्ततिः इत्युक्ते समज्ञानप्रवाहः मनसि यदा तिष्ठति तदुपासनम् इति उच्यते। अस्माकं समज्ञानं न तिष्ठति, किञ्चित् कालं भाषणं शृण्वन्ति, मध्ये एव मनः सायङ्काले चापानं किं स्यादिति एकं टूर् कृत्वा आगच्छति पुनः, तत् तुल्यप्रत्ययसन्ततिः इति न उच्यते। अतः तदुक्तं तत्र असङ्कीर्णा अतत्प्रत्ययैः। योऽयं यद् एतद् लक्ष्यमस्ति मनसः तद् भिन्नप्रत्ययः यथा मनसि न उदीयात् तथा चेत् ज्ञानप्रवाहः मनसि तदुपासनम् इति उच्यते इति आचार्यपादानां वचः। उपनिषदि उच्यते तत्र धनुषः उपमानं रूपकं दीयते। धनुः गृहीत्वा यथा योद्धा किं करोति? धनुर्गृहीत्वा निद्राति वा? न, सः बाणप्रयोगं कुर्यात्। तच्च कथं क्रियते? अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत् इति उक्तम्। अप्रमत्तेन, प्रमादो अनवधानता इति कोशः। प्रमादो नाम अनवधानता, इनअटेंटिवनेस, तद् न स्यात्। अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत्। शरवत् तन्मयः भवेत्। शरः कुत्र तन्मयः भवति? लक्ष्ये तन्मयः भवति। लक्ष्यं स्पृष्ट्वा पुनः न प्रत्यागच्छति, तत्रैव तन्मयः भवति। तथा मनः अपि ध्यानवस्तुनि एव संलग्नं वा तत्रैव विलीनं भवेत्। एतद् उपासनायाः स्वरूपम् उपनिषत्सु। अन्ते एकं ज्ञातव्यं तत्त्वं वक्तव्यम्। एतत् सर्वं तु कृतं, साधु भवतु, किन्तु मन्त्राणां कश्चन उपदेष्टा स्यात्। स्वयम् आचार्यः अपि लिखति खलु, श्रोत्रियं ब्रह्मनिष्ठं सः समुपगच्छेत् गुरूपसदनम् इति उच्यते। तर्हि अधुना ओङ्कारमन्त्रस्य उपदेष्टा कः? सर्वे छात्राः पृच्छेयुः। आं, वयमपि ओङ्कारमेव जपामः इतः परम्। अधुना उपदेष्टा कः इति प्रश्नः। गुरुः उपदेष्टा। आं, स च गुरुः कः? यतोहि गुरुः न प्राप्तः, अत एव अस्माभिः जपः न कृतः इति वयं कारणं प्रदर्शयामः इति पूर्वमेव चिन्तयित्वा ऋषयः प्रोक्तवन्तः। तदा एव ते प्रोक्तवन्तः, तमेवैकं जानथ आत्मानं स्वस्ति वः पाराय तमसः परस्तात्। ततः पूर्वम् उच्यते, ततः पूर्वं मुण्डकोपनिषदि तत्र पाठः अस्ति। आचार्यः ऋषिः वदति, ओमित्येवं ध्यायत आत्मानं स्वस्ति वः पाराय तमसः परस्तात्। तमेवैकं जानथ आत्मानं अन्या वाचो विमुञ्चथ इति स्पष्टं प्रोक्तमस्ति। अन्या वाचो विमुञ्चथ, किमर्थम्? अमृतस्य एष सेतुः। तर्हि किं करणीयम्? ओम इत्येवं ध्यायथ आत्मानं स्वस्ति वः पाराय तमसः परस्तात् इति आशीर्वचनमपि विद्यते गुरूणां। पुनः अन्यः गुरूपदेशः नापेक्षितः, ऋषीणां गुरूपदेशः कृतः। अधुना अस्माभिः तस्य उपासनं केवलं करणीयं विद्यते इत्युक्त्वा अत्र विरमामि। जय राम। प्रश्नाः लघु क्रियन्ताम्, उत्तराणि अपि लघूनि अपेक्षितानि।
अधुना बहवः एव जनाः देहसौकर्यरक्षार्थम् ओङ्कारं जपन्ति, किं तेषामपि जपसिद्धिर्भवति? आं प्रश्नः समीचीनः अस्ति। ओङ्कारं चेत् जपेत् तेषां जपसिद्धिर्भवति वा इति समीचीनः प्रश्नः। तत्र उत्तरम् इदमेव। आं भवति इत्येव उत्तरं। कथं? मोबाइल द्वारा डायल क्रियते चेत् किं कनेक्षन् भवति वा इत्युक्ते भवत्येव। तत्र किन्तु अनेके विषयाः संकीर्णाः। तत्र मोबाइल मध्ये सिम स्यात् भोः, तथा यत्र ओङ्कारस्य उच्चारणं क्रियते तत्र मनः एकाग्रता इति अनेके अर्हता प्रोक्ताः योगशास्त्रेषु। ते च सर्वसिद्धान्तसम्मताः नियमाः वेदान्तिभिः साक्षात् स्वीकृताः यमनियमादयः। तेषां परिपालनं कुर्वन्तु, जपं च कुर्वन्तु। सिद्धिर्न भवति चेत् आगत्य पृच्छन्तु। संध्यायाः गायत्र्यां लयः, गायत्र्याश्च ओङ्कारे लयः। अत्र लयपदेन किं वस्तुतः बोद्धव्यम् इति एव किञ्चित् प्रष्टव्यम्। आं, सम्यक् प्रश्नः अस्ति। अत्र उच्यते संध्यायाः गायत्र्यां लयः इत्यस्य लयशब्देन किम् उच्यते इति प्रश्नः। संध्योपासनेन यद् भवेत्, किं भवेत्? मनसः बहिः विक्षिप्तं यद् मनः तद् एकत्र आगच्छेत्, तत् केवलं गायत्री मन्त्रेणापि भवति इति सः अर्हतरः भवेत्। गायत्री मन्त्रम् एव जपन् पुरुषः यदि एकाग्रतायां प्रगतिं प्राप्नुयात् तर्हि केवल ओङ्कारपाठेनैव गायत्री मन्त्रः प्रोक्तः स्यात्। अत्र उदाहरणं भगवद्भिः श्रीरामकृष्ण परमहंसैः प्रोक्तम् एकवारम् अत्र पुनः व्याहरामि। कीर्तनं क्रियते। वङ्गदेशे तु कीर्तनम् अत्यन्तं प्रसिद्धं वैष्णवानां मध्ये। तत्र भगवान् श्रीरामकृष्णः चैतन्यदेवस्य उदाहरणं ददाति। आदौ सः पूर्णं श्लोकं पठति। पठन् पठन् तस्य मनः तत्रैव रतं भवति। यदा सः श्लोकारम्भे एव पुनः तस्य मनः अन्तर्गच्छति, अन्य श्लोकं व्याहर्तुमपि न प्रभवति। कथं? मनः संलग्नम्, आत्मनि संलग्नम्। अनन्तरं स च शब्दः अपि गतः। कृ इति केवलं व्याहरति सः। तत्र उच्यते पूर्णश्लोकः एकस्मिन् शब्दे, एकः शब्दः एकस्मिन् वर्णे यथा लयं गतः तथा सर्वं सन्ध्योपासनं गायत्री मन्त्रे गायत्री च ओङ्कारे इति ज्ञातव्यम् इति प्रतीमः वयम्। लयपदेन वस्तुतः कस्यापि कुत्रापि लयः न, यत् फलम् इष्टं तद् एतेन भवति, तेनापि भवति, तेनापि भवति इति एव। फलम् इति न, मनसः ऐकाग्र्यम् इत्येव उक्तं खलु। तच्च संध्याया यद् भवति तत् केवलं गायत्र्या सम्भवम्, अधिकारी भेदात् अथवा उन्नतिवशात् तत् केवलम् ओङ्कारेणापि सम्भवम् इति फललाभः एव वस्तुतः एवम्। एवं चेत् ओङ्कारः केवलं विशिष्टाधिकारिणः कृते एव, न तु सर्वेषां कृते इति आपतितम्। विशिष्टाधिकारिणां कृते इत्युक्ते यस्य मनः केवलं संध्याया एव एकाग्रं भवति तस्य कृते गायत्री केवलं न उपदिष्टा, नापि केवलम् ओङ्कारः, तेन संध्या एव कर्तव्या खलु। अन्यथा सर्वेषां कृते लयः अस्ति एव, केवलम् ओङ्कारस्य एव उपदेशः अस्तु, कुतः सर्वेषाम् उपदेशः? एवमस्ति। यदा वेदविद्यालयं प्रवेष्टुम् इच्छवः छात्राः आगच्छेयुः भर्तिपरीक्षा, तदा साक्षादेव किमर्थं द्वितीयवर्षे प्रवेशः न शक्यते? आदौ प्रथमप्रवेश तेषामपि लक्ष्यमेकमेव। तदेव तु वदामि, अधिकारिभेदादेव ओङ्कारस्य उपदेशः वर्तते, न तु सर्वेषां कृते साधारणः उपदेशः खलु इति अङ्गीक्रियते न वा इत्येव मम प्रश्नः। न, सर्वेषां कृते न इति वदामः। सर्वेषां कृते भवेत्, तत्र प्रयासः अधिकः स्यात्। यदि अर्हः भवेत् तस्य प्रयासः न्यूनः भवेत् इति एवं भेदः विद्यते एव। एवम् अधिकारिभेदेन भेदः विद्यते एव। सर्वेभ्यः वक्तृभ्यः प्रश्नकर्तृभ्यश्च
धन्यवादान् वितरामः। एतत् सत्रम् अत्रैव समाप्तिं गच्छति। इदानीं तत्र बहुकालं यावत् वयं वेदान्तं श्रुतवन्तः। इदानीमेव अस्माभिः श्रुतम् अकार उकार मकार इति त्रयाणाम् एकत्र संयोगः क्रियते चेत् ओम् इति आगच्छति। ओम् इति ब्रह्मस्वरूपम् आनन्दस्वरूपम्, अस्माभिरपि आनन्दः अधिगन्तव्यः। तत्र विविधैः अनुष्ठानैः विविधाः आनन्दाः उपलभ्यन्ते, अनुभूयन्ते। गीतेन आनन्दः कश्चन विशिष्टः आनन्दः, नृत्येन कश्चन विशिष्टः आनन्दः, चित्ररचनेन कश्चन विचित्रः आनन्दः। इदानीं रामकृष्ण मिशन् विवेकानन्द विश्वविद्यालयस्य छात्राः एवं विविधान् आनन्दान् एकत्र अस्माभ्यं प्रयच्छन्ति। कार्यक्रमस्य नाम वर्तते नृत्य गीत चित्रमिति। सर्वे अनुभवन्तु। प्रलय
मधुवादैर्भूष्यन्ते इमे छात्राः। अत्र यदा वयं नृत्यगीतयोः लग्नाः आस्म तदा एव एते वदन्ति केशवधृत किमपि विशिष्टं शरीरं धृत्वा केशवः अवतीर्णः, अत्र चित्ररूपेण अपि मध्ये अवतीर्णः अस्ति, तदिदानीं दृष्टम्। इदानीं चतुर्थं सत्रम् आरभ्यते। अस्मिन् सत्रे द्वौ वक्तारौ प्रथमः वक्ता भवति रामकृष्ण मिशन विवेकानंद विश्वविद्यालयस्य संस्कृताध्ययन विभागे अध्यापकः नीरज कुमार भार्गव महोदयः। द्वितीयः वक्ता भवति निखिलेश चक्रवर्ती महाभागाः। एते अनुरुध्यन्ते कृपया मंचं समागच्छन्तु इति। एवञ्च अत्र प्रश्नकर्तृत्वेन नागराज भट्ट महोदयाः एवञ्च विवेक कर्मकार महोदयाः उपस्थास्यन्ते। प्रथमं नीरज कुमार भार्गव महोदयः एतेषां ब्रह्मलक्षणम् इति विषयः वर्तते, तस्मिन् विषये स्वभाषणं प्रस्तुवन्तु। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेश्च विज्ञस्वराट् तेने ब्रह्महृदायाति कवये मुह्यन्ति यत्सूरयः सत्यं परं धीमहि। अहं भक्तां समेषां पुरतः यद्यपि मया ब्रह्मलक्षणं प्रतिपादनीयम् आसीत्, तथापि अधुना मम मनसि ब्रह्मलक्षणे विवादः समुत्पन्नः अस्ति। व्याकरणरीत्या ब्रह्मलक्षणे विवादं भवतां विनोदाय समुपस्थाप्य। लक्षणप्रमाणाभ्यां वस्तुसिद्धिः भवति अथवा प्रमेयसिद्धिः प्रमाणाद्धि प्रमाण सिद्धिस्तु लक्षणात् इति कृत्वा लक्षणस्य उपयोगः अस्ति। तच्च लक्षणं द्विविधं भवति, स्वरूपलक्षणं तटस्थलक्षणं च। अहं पूर्वं स्वरूपलक्षणस्य उपरि विचारं समुपस्थापयामि। अद्वैत वेदान्ते स्वरूप लक्षणम एकं श्रुतिवाक्यम् आश्रित्य प्रवर्तते। सत्यं ज्ञानम अनंतं ब्रह्म। अत्र सत्यम् इति प्रथमान्तं पदमस्ति, ज्ञानम् इति प्रथमान्तं पदमस्ति, अनन्तम् इति प्रथमान्तं पदमस्ति, ब्रह्म इति प्रथमान्तं पदमस्ति। समान विभक्तिक पदयोर मध्ये नाम समान विभक्तिक पदोपस्थापितयोः अर्थयोर मध्ये अभेदः भवति इति समेषां सिद्धान्तः अस्ति। अतः सत्यं ब्रह्म नाम सत्याभिन्नं ब्रह्म, ज्ञानं ब्रह्म नाम ज्ञानाभिन्नं ब्रह्म, अनंतं ब्रह्म अर्थात अनंताभिन्नं ब्रह्म। स्वरूप लक्षणं तदेव भवति यत् तस्य स्वरूपं भवति, स्वरूपेण तस्य स्वरूपं यदा प्रतिपाद्यते तत् स्वरूप लक्षणं भवति। अतः सत्यं ज्ञानम् अथ च अनन्तं ब्रह्मणः स्वरूपमेव अस्ति। अतः एतत् लक्षणं
स्वरूपलक्षणम् इत्युच्यते। परन्तु नेदं रोचते। कारणम् अपरं श्रुतिवाक्यमस्ति, यः सर्वज्ञः सर्ववित् यस्य ज्ञानमयं तपः इति वाक्यमस्ति। तत्र सर्वज्ञः, यः सर्वज्ञः सर्ववित्, सर्वज्ञः इत्यत्र कर्तरि प्रत्ययः अस्ति, यच् प्रत्ययः। सर्ववित् इत्यत्र कर्तरि क्विप् प्रत्ययः अस्ति। अतः यः सर्वज्ञः सर्ववित् इति श्रुतिवाक्यस्य अर्थः जायते, यः यद्विषयक विशेषज्ञानवान् भवति स तद्विषयक सामान्यज्ञानवान् भवति। अतः अनेन श्रुतिवाक्येन तु ब्रह्मणि ज्ञानाश्रयत्वं प्रतिपाद्यते। सत्यं ज्ञानम् अनन्तं ब्रह्म अनेन श्रुतिवाक्येन ब्रह्मणि ज्ञानरूपत्वं प्रतिपाद्यते। एवं च उभयोः श्रुतिवाक्ययोर्मध्ये विरोधः अस्ति, तस्मात् ब्रह्मलक्षणे विवादः। यतोहि द्वितीयेन श्रुतिवाक्येन ब्रह्मणा इदं तटस्थलक्षणम् इति आगच्छति। ज्ञानाश्रयत्वं, ज्ञानाश्रयभूतं ब्रह्म, यः यत् विषयक विशेष ज्ञानवान् स तद्विषयक सामान्य ज्ञानवान् भवति इति तस्य श्रुतिवाक्यस्य अर्थः। अतः ज्ञानवान् अस्ति ब्रह्म, ज्ञानवद् अस्ति, ज्ञान रूपं नास्ति। अतः यदि प्रथमे श्रुतिवाक्ये अभेदः प्रतिपाद्यते चेत् द्वितीयेन वाक्येन साकं विरोधः। एवं च नैव इदं स्वरूपलक्षणं ब्रह्मणः, अपि तु नैयायिकाभिमतं तटस्थलक्षणमेव इदं ब्रह्मणः इति अङ्गीकर्तव्यम्। यतोहि द्वितीयेन वाक्येन ज्ञानाश्रयत्वम् इति आगच्छति, तदेव च नैयायिकसम्मतमस्ति, ज्ञानाश्रयत्वम् आत्मनो लक्षणमस्ति। तर्हि यदि द्वितीयं श्रुतिवाक्यं स्वीकुर्मः चेत् प्रथमस्य श्रुतिवाक्यस्य का गतिः? ज्ञानाभिन्नं ब्रह्म इति प्रथमेन श्रुतिवाक्येन प्रतिपाद्यते, द्वितीयेन श्रुतिवाक्येन तु ज्ञानाश्रयत्वम् इति प्रतिपाद्यते। तर्हि अस्माकं वैयाकरणानां वा अथवा समेषामपि वेदान्तिनामपि अयं सिद्धान्तः अस्ति यत् गुणगुणिनोः अभेदः। ब्रह्मणः गुणमस्ति ज्ञानं, ज्ञानरूपं तन्नास्ति। अतः गुणगुणिनोः अभेदः इति न्यायम् आश्रित्य तत्र प्रथमे श्रुतिवाक्ये अभेदः उच्यते। तस्मात् अनेन द्वितीयेन श्रुतिवाक्येन साकम् एवं प्रकारेण विरोधः परिहर्तुं शक्यः अस्ति। अतः नेदं ब्रह्मणः स्वरूपलक्षणम् अद्वैतैः प्रतिपाद्यते। अद्वैतिनः कथं संगतिं कुर्वन्ति इति, पूर्वं तु यत् लक्षणमस्ति असाधारणधर्मः लक्षणम्, असाधारणः यः धर्मः भवति तदेव लक्षणं भवति। धर्मस्य परिभाषा अस्ति तद्वृत्तित्वम्। ज्ञानं ब्रह्मणि यदि ज्ञानरूपं तत्, तर्हि ज्ञानं तत्र वृत्ति नास्ति। तर्हि ज्ञानं पृथिव्यां गन्धः तिष्ठति, अतः पृथिव्याः लक्षणं गन्धः। यदि पृथिव्याः लक्षणं नास्ति, यः यस्मिन् तिष्ठति शतस्य धर्मः भवति तदेव च लक्षणं भवति। पृथिव्यां गन्धः तिष्ठति, अतः पृथिव्याः लक्षणम् अस्ति गन्धः। अतः ब्रह्मणि ज्ञानम् अस्त्येव नहीं, तत्तु ज्ञानरूपमेव अस्ति। तर्हि कथं तल्लक्षणम्? एतस्य विरोधस्य परिहाराय अत्र अद्वैतिनः वदन्ति यत् एकस्मिन्नपि वस्तुनि धर्मधर्मी भावः भवति, तदपि अस्माभिः कदाचित् अङ्गीक्रियते। तादात्म्येन वस्तु स्वस्मिन्नेव तिष्ठति। अतः यद्यपि तद् ज्ञानरूपमेव अस्ति, तथापि ज्ञानं ज्ञाने तादात्म्येन तिष्ठति। अतः ब्रह्मणः ज्ञानम् अपि असाधारणः धर्मः।
अतः तस्य असाधारणः धर्मः ज्ञानमस्ति इति कृत्वा ज्ञानाभिन्नं ब्रह्म, सत्याभिन्नं ब्रह्म, आनन्दाभिन्नं ब्रह्म इति प्रतिपादयितुं शक्यते। तर्हि द्वितीयश्रुतिवाक्यस्य कथं विरोधपरिहारः? तत्र तु सर्वज्ञः वदति, नाम सर्वविषयज्ञानवान् इति वदति। तर्हि तत्रापि ज्ञानाश्रयत्वं तादात्म्येन स्वीकर्तव्यम्। तत्रापि ज्ञानाश्रयत्वं तादात्म्येन अङ्गीक्रियते चेत् अनेन श्रुतिवाक्येन साकं तस्य श्रुतिवाक्यस्य कश्चन विरोधः नास्ति। एवं च वाक्यद्वयमपि द्वैतेपि तयोः समन्वयः कर्तुं शक्यते, अद्वैतेपि समन्वयः कर्तुं शक्यते। अतः अयं कस्य मतं स्वीकुर्मः इति कृत्वा अत्र विवादः। एवं अद्वैत वेदान्ते तु इदं स्वरूपलक्षणमस्ति। पुनः द्वितीयं लक्षणं भवति तटस्थलक्षणं। तटस्थलक्षणं किं भवति? तर्हि यावत् लक्ष्यकालम् अनवस्थितत्वे सति यत् व्यावर्तकं भवति तदेव तस्य वस्तुनः तटस्थलक्षणं भवति। यथा पृथिव्याः तटस्थलक्षणमस्ति गन्धः। कारणं गन्धः पृथिव्यां यावल्लक्ष्यकालं न तिष्ठति। उत्पत्तिकाले पृथिव्यां गन्धः न तिष्ठति। कारणं नैयायिकानां कश्चन सिद्धान्तः अस्ति, उत्पत्तिकालीनं द्रव्यं क्षणं निर्गुणं निष्क्रियं च तिष्ठति। अतः उत्पत्तिकालीने पृथ्वी रूपे द्रव्ये गन्धः न तिष्ठति, ततः परम् एव तिष्ठति। अतः तत् यावल् लक्ष्यकालं न तिष्ठति। अतः गन्धः पृथिव्याः तटस्थलक्षणं भवति। तथैव ब्रह्मणः तटस्थलक्षणं किं? तर्हि तत्र वेदांत परिभाषायां ब्रह्मणः 9 तटस्थलक्षणानि प्रोक्तानि सन्ति। पुनः एकम् अपरमपि तटस्थलक्षणं प्रोक्तमस्ति। अतः 10 तटस्थलक्षणानि तत्र ब्रह्मणः प्रोक्तानि सन्ति। तत्र श्रुतिवाक्यं प्रमाणमस्ति। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिशंविशन्ति। पुनः आनन्दाध्येभिः खलु इमानि भूतानि जायन्ते इदमपि श्रुतिवाक्यमस्ति। एवं च जगत् जन्मकर्तृत्वं, जगतः स्थितिकर्तृत्वं, जगल्लयकर्तृत्वं च ब्रह्मणः तटस्थलक्षणं भवति। कर्तृत्वस्य परिभाषा तत्र वेदांत परिभाषाकारेण प्रोक्ता अस्ति। ज्ञान चिकीर्षा कृतिमत्वं। कर्तृत्वं नाम ज्ञानवत्वं, चिकीर्षावत्वं, कृतिमत्वं च। अतः त्रिविधं कर्तृत्वम् अस्ति इति कृत्वा एकम् एकं लक्षणं त्रिविधं भवति। जगत् जन्म कर्तृत्वम् एतस्य स्थाने अधुना 3 लक्षणानि भवन्ति।